नम ईरिण्याय च प्रपत्याय च नम किगंशिलाय च क्षयणाय च नम कपर्दिने च पुलस्तये च नमो गोष्प्याय च घ्रह्याय च नमस्तल्प्याय च गेहाय च नम काट्याय च गौवरेष्टाय च नमो हृदयाय च निवेशप्याय च नम पागुंसव्याय च रजस्याय च नम शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम उर्व्याय च सूर्म्याय च नम पर्ण्याय च पर्णशद्याय च नमो पगुरमाणाय चाभिघ्नते च नम आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नम वीक्षिणकेभ्यो देवानागं हृदयेभ्यो नमो विचिन्वत्केभ्यो देवानागं हृदयेभ्यो नम आनिहृतेभ्यो देवानागं हृदयेभ्यो नम आमिवत्केभ्यः देवानागं हृदयेभ्यः। ॐ अग्निश्च मा घर्मश्च मे अर्कश्च मा सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मा आदितिश्च मे धीतिश्च मा दौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तां मृश्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतञ्च मे अहोरात्रयो हृष्प्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् इति नवमोऽनुवाकः।